चरणकमलेभ्यो नमः। वस्त्रं समर्पयामि। श्रीगुरुचरणकमलेभ्यो नमः। चन्दनं समर्पयामि। श्रीगुरुचरणकमलेभ्यो नमः। अक्षतां समर्पयामि। श्रीगुरुचरणकमलेभ्यो नमः। पुष्पं समर्पयामि। श्रीगुरुचरणकमलेभ्यो नमः। धूपं समर्पयामि। श्रीगुरुचरणकमलेभ्यो नमः। दीपं समर्पयामि। श्रीगुरुचरणकमलेभ्यो नमः। आचमनीयं समर्पयामि। कमलेभ्यो नमः। नैवेद्यं समर्पयामि। श्रीगुरुचरणकमलेभ्यो नमः। आचमनीयं समर्पयामि। श्रीकमलेभ्यो नमः। ताम्बूलं समर्पयामि नमः। श्रीफलं समर्पयामि। श्रीगुरुचरणकमलेभ्यो नमः। हरार्तिख्यं कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। आरार्तिक्यं समर्पयामि। श्रीगुरुचरणकमलेभ्यो।